अथ पंचमोऽध्याय रुद्रसूक्त। ओं भुः ओं भुवः ओं स्वः। ओं नमस्ते रुद्रमन्यव उतोत ऐकवे नमः। बाहुभ्यां उत ते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनमाशन्त मया गिरिशन्तापि चाकशिः। जामिखं गिरिशान्तहस्ते बिभ्रकस्तवे शिवां गिरिदत्तां कुर्माहि गंसीः पुरुखं जगद। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। जथा नः सर्वमि जगदक्षुकंसमना असत। अद्य वोचदधिवक्ता प्रथमो देव्यो भिखक। अहिमश्च सर्वाञ्जं भयन्त सर्वाश्च जातु धान्योदराचिः परासुव। असोजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जय चैन गं रुद्रा अभितो दिक्षुषिताः सहस्रशो वेखागुहेड इमये। असोजो वसर्पति नीलग्रीवो विलोहितः। उतेन गोपा अदृशन नदृशन नुदहार्जः। सरदृष्टो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे। अथो जे अस्य सत्त्वानो हन्तेभ्यो करन् नमः। प्रमुञ्च धर्मनस्तममुभयो रारत्कन् योर्जयाम। जाश्च ते हस्त इखवः पराता भगवो वपं। विज्यन्दनु कपडिनो विशल्यो माणवाम् उत। अनेशन्नस्य जा इखव आबुरस्य निखङ्गतिः। जाते हेतिर्मीजुष्टमस्ते बभूव ते धनुः। तयास्मान् विश्वतस्तमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुदिस्तवारे अस्मन्ने देहि तम्। अवतत्य धनिष्ठकं सहस्राक्षशते खुदे। निशिर जह शल्याना मुखा शिवो न सुमनावो। नमस्त आयुधया नाथताय दृष्णवे। उभाभ्याम उत ते नमो बाहुभ्यां तव धान्मणे। मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं। मानो वदेहि पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिकः। मानस्तोके तनये मान आयुखि मानो गोखु मानो अश्वे खुरीरिकः। मानो वीरान्नुद्रभामिनो बधिरहमन्तः। सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनाने दिशांजपतये नमः। नमो वृक्षेभ्यो ऋकेशेभ्यो पशूनांपतये नमः। नमः शक्मीन्द्राय त्रिखिमदेपथीनांपतये नमः। नमो हरिकेशाय पवित्रेण पुष्टानांपतये नमः। नमो बबलुषाय व्याधीने नानांपतये नमः। नमो भवसे ते जगदांपतये नमः। नमो रुद्राय तारणे क्षेत्राणांपतये नमः। नमः सूताय हन्ति वनानांपतये नमः। नमो रोहिताय स्थपतये वृक्षाणांपतये नमः। नमो भुवन्ते वारिवृषकृताय उखदीनांपतये नमः। नमो मन्त्रिणे वाणिज्यक्षाणांपतये नमः। नमः उच्चैर्गोखाय क्रन्दयते पत्तीनांपतये नमः। नमः क्रस्ताय धावते सुस्तनांपतये नमः। नमः समानाय निव्याधिन आव्याधिनीनांपतये नमः। नमो निखङ्गिण ककुवायस्तेनानांपतये नमो। नमो निचेर्वे परिचराय रण्यानांपतये नमः। नमो वंचते परिवंचते स्थायुनांपतये नमः। नमो निखङ्गिण इकुधिमते तस्कराणांपतये नमः। नमः स्रगाभ्यो जिगागो सदद्भ्यो उष्णतांपतये नमः। नमो सिंहदद्भ्यो नक्तञ्चरदद्भ्यो क्रन्दानांपतये नमः। नमः उष्णेषिणे गिरिचराकुलुञ्चानांपतये नमः। नमः इकुमदद्भ्यो धनवायिभ्यश्च वो नमः। नमः तन्वानेभ्यो प्रददानेभ्यश्च वो नमः। नमः छदद्भ्यो यदद्भ्यश्च वो नमः। नमो विसृजदद्भ्यो विददयदद्भ्यश्च वो नमः। नमः सपदद्भ्यो जाग्रदद्भ्यश्च वो नमः। नमः शयानेभ्यः आसीनेभ्यश्च वो नमः। नमस्तिष्ठदद्भ्यो धावदद्भ्यश्च वो नमः। नमः सभाभ्यः सभापतिभ्यश्च वो नमः। नमो श्वेभ्यो श्वेपतिभ्यश्च वो नमः। नमः आव्याधिनीभ्यो विविधदयन्तीभ्यश्च वो नमः। नमः उगणाभ्यश्च गोमतीभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। नमो ग्रस्तेभ्यो ग्रसपतिभ्यश्च वो नमः। नमो विरूपेभ्यो शुरूपेभ्यश्च वो नमः। नमः सेनाभ्यः सेनानीभ्यश्च वो नमः। नमो रथिभ्यो अरथेभ्यश्च वो नमः।
नमः अक्षत्रभ्यः संग्रहीतृभ्यश्च वो नमः नमो महदेभ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षिपूरतकारेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निकादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमः नमः श्वनिभ्यो मगेभ्यश्च वो नमः नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पुष्पतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय शतधनमने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीडुष्टमाय च खुमते च नमो रसवाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्रयाय च प्रथमाय च नमः आश्वे चाजिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च पगलभ्याय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च अक्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः आशुषेणाय च शूरथाय च नमः शूराय च ववेदिने च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो द्रष्णवे च प्रमुषाय च नमो निखङ्गिणे च खुदिमते च नमः तीक्ष्णे खवे च आयुधिने च नमः स्वायुधाय च सुधर्मणे च नमः श्रुत्याय च पंथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वेशन्ताय च नमः कूप्याय च वट्याय च नमो विघ्राय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंभवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवजाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवाय च मयूभवाय च नमः शंकरकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय च तरणाय च नमस्तीर्थाय च कुल्याय च नमः शक्त्याय च फेन्याय च नमः सिकत्याय च प्रवाहजयाय च नमः किगौशीलाय च अक्षणाय च नमः कपर्ददिने च पुलस्ते च नमः हिरण्याय च प्रपथ्याय च नमो वज्राय च गोष्ठाय च नमस्तल्प्याय च गेहजयाय च नमो हृदयजयाय च निवेकोयाय च नमः काट्याय च गौरिष्ठाय च नमः शुक्याय च हरित्याय च नमः पाकंसव्याय च रजस्याय च नमो लोप्याय च उलोप्याय च नमः ऊर्व्याय च सुव्याय च नमः पर्णनाय च पर्णनसदाय च नमः उद्गृमाणाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमः इकुक्रदद्यो धनुक्रदद्यश्च वो नमः नमो वह किरिकेभ्यो देवानाकुरदेभ्यो नमो विचिन्नवत्केभ्यो नमो विक्षीणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां भेन्मारमोचनः किंचनाम मतं निमारुद्राय तवसे कपर्दिने अक्षयद्वीराय प्रब्राह्मयमतिः जता समसदद्विपदे चतुष्पदे विश्वं पुष्टं ग्राम्ये अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाः बेखजी शिवा ऋतस्य बेखजी तया नमुडजीवसे परिणो रुद्रस्य हेतिर्मणतु परितेकस्य दुर्मतिर्गायोः अवस्थिरां भगवद्भ्यस्त
नुख मीड वस्तु काय तनयाय मृड मी दुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन निदाय कृतिम वसान आचर पिनाकम विप्रदा गहि विकिरेन्द्र विलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयो निमस्मन्नि वपन्तुताः सहस्राणि सहस्रशो बहवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्याम् तेखागो सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महतयर्ण व्यन्तरिक्षे भवा अधि तेखागो सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवगो रुद्रा उपश्रिताः तेखागो सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः अक्षमाचराः तेखागो सहस्रयोजने वदन्वानि तन्मसि जे वृक्षेखो शक्पिञ्जरा नीलग्रीवा विलोहितः तेखागो सहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखास कपड़दिनः तेखागो सहस्रयोजने वदन्वानि तन्मसि जे पथां पथे रक्षय एलव्रदा आयुर्जुदः तेखागो सहस्रयोजने वदन्वानि तन्मसि जे तीर्थानि प्रतरन्ति स्रकाहसानि खङ्गिणः तेखागो सहस्रयोजने वदन्वानि तन्मसि जन्ये खो विविध दयन्ति पात्रे कुपितो धनान्न तेखागो सहस्रयोजने वदन्वानि तन्मसि ज एतावन्तश्च भूयागं षष्ठ दिशो रुद्राभितस्थिरे तेखागो सहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो चेद्विजेखां वर्खमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जनद्विखमो जश्च नोद वेष्टितमेखाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जेखां वात ऐखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जनद्विखमो जश्च नोदवेष्टितमेखान् जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखां मण्डमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जनद्विखमो जश्च नो द्वेष्टितमेखान् जम्बे दद्मः ॐ स्वः भुवः भुः इति 5मोऽध्यायः।